आरम्भं करोतु महोदय। नमस्ते सर्वेभ्यः। ॐ वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। धन्यवादः महोदय। धन्यवादः। सर्वेभ्यः स्वागतम् अस्ति पुनः। गतवारचतुष्टयम् अन्या शिक्षिका पाठितवती, सम्यक् प्राचलत् इति आशये। अस्तु, वयं पुनः अन्वयरचनां स्वीकुर्मः। व्याकरणे वयं समासानां विषयं अधीतवन्तः। निजन्तं नत्वं सनादिप्रत्ययः तद्धिताः एतत् सर्वम् अधीतवन्तः। केवलं अलङ्काराः छन्दः इति अवशिष्यते। तत् वयं रामनारायण महोदय दयेन पठिष्यामः। सः अग्रे पाठयिष्यति। तत् विहाय 12 रघुवंशश्लोकाः अवशिष्यन्ते। तान् वयं पठिष्यामः। अस्तु, कोऽपि स्मरति वा अन्तिमं श्लोकं वयं किं पठितवन्तः इति? रघुवंशात् श्लोकं यदि न स्मरति चेत्, स्मरणे अस्ति चेत् भावः अपि स्मरणे अस्ति चेत् सम्यक्। सिंहः दिलीपं Dilipah, he tries to pull his sword out, and then his hand gets stopped, and then the Simha is talking to him in Manushya Vacha. संस्कृतं विस्मृतवती भवति। तदनन्तरं सिंहम् अवदत्, चिन्ता मास्तु, भवतः यशः न नाश्यति। किं कारणेन नाश्यति? भवतः प्रयत्न अकरोत्, किन्तु अत्र भवतः प्रयत्नः निष्फल जात। तदर्थं भवतः यश न नाशयति, नश्यति। सत्यं। तदनन्तरं पुनः दिलीपः वदति किल, एषा धेनुः तस्याः शिशुः अस्ति। सः शिशुः
मातुः आगमनम् आ, आम, अपेक्षते। आ, अतः धेनुं त्यजतु इति वदति। Yeah. Mama shariram खादय इति। धेनोः स्थाने मम शरीरं खाद इति अवदत्। तदनन्तरं किं भवति इति अद्य पश्यामः। कः कर्तुम् इच्छति? षट्चत्वारिंशत्तम श्लोकः अस्ति। अस्तु, सर्वे मिलित्वा कुर्मः। किञ्चित् किञ्चित् राजश्री महोदय पठति वा? नमस्ते महोदय। नमस्ते महोदय। सुधा न दृश्यते वा? न हस्तम् उन्नयति सुधा महोदय। मिलित्वा कुर्मः। प्रथमं भवती करोतु, तदनन्तरं सुधा महोदयाम् आह्वयामि। अस्तु महोदय। अथान्धकारं गिरिगह्वराणां दंष्ट्रामयूखैः शकलानि कुर्वन् भूयस्स भूतेश्वरपार्श्ववर्ती किञ्चित् विहस्यार्थपथिं बभाषे। उत्तमं, पुनः पठतु। अथान्धकारं गिरिगह्वराणां दंष्ट्रामयूखैः शकलानि कुर्वन् भूयस्स भूतेश्वरपार्श्ववर्ती किञ्चित् विहस्यार्थपथिं बभाषे। उत्तमम्। अथान्धकारं गह्वराणां दंष्ट्रामयूखैः शकलानि कुर्वन् भूयः स भूतेश्वरपार्श्ववर्ती किञ्चित् विहस्यार्थपतिं बभाषे। सामान्य अर्थः कः इत्युक्ते सिंहः पुनः दिलीपं वदति। कीदृशं वदति? तस्य यदि सिंहः वक्तुम् आरब्धवान् तदा तस्य दंष्ट्रकिरणैः गुहायाः अन्धकारं नाशयति। एवम् अस्ति। सामान्यार्थः दिलीपस्य वचनं श्रुत्वा शिवकिङ्करः कुम्भोदरः पुनः तम् उक्तवान्। अत्र दंष्ट्रमयूखः, दंष्ट्रस्य किरणः, दंष्ट्रः इत्युक्ते दन्ताः। तस्मात् किरणाः ये आगच्छन्ति ते गुहायाः अन्धकारं नाशयन्ति। सो ग्लिटरिंग वाइट टीथ इति प्रायः कवि वक्तुम् इच्छति। Crushed toothpaste. यथा एतं श्लोकं मया प्रथमवारं पठितं अष्टपदौ अपि तादृशम् एकं श्लोकमस्ति। कृष्णः राधां वदति, सा कुपिता अस्ति कृष्णस्य उपरि। सः कृष्णः अन्या गोपिकायाः सह क्रीडति इति राधिकायाः कोपमस्ति। तदा कृष्णः वदति, वदसि यदि
दन्तरुचि कौमुदीं न वदसि यदि किञ्चित् वदसि यदि दंष्ट्ररुचि कौमुदीं हरति मम तिमिरमघोरम्। यदि भवती वदति कृपया वदतु। सा किमपि न वदति, कुपिता अस्ति, अतः किमपि न वदति। तदा कृष्णः वदति यदि भवती वदति चेत् भवत्याः दन्ताः तस्मात् किरणाः ये आगच्छन्ति ते मम मनसि यत् अन्धकारमस्ति तत् सर्वं नाशयति इति उत्तमं गीतमस्ति। अहं कक्षानन्तरं प्रेषयिष्यामि। वदसि यदि किञ्चिदपि दन्तमुखि कौमुदीं दन्तः कौमुदी इव अस्ति इति सः वदति। अस्तु, पदविच्छेदं करोतु। अथ हा, अंधकारं गिरिगह्वराणां दंष्ट्रामयूखैः शकलानि कुर्वन्। दंष्ट्रामयूखैः एकमेव पदं, समस्तपदमस्ति। समस्तपदं। शकलानि कुर्वन् भूयः सः भूतेश्वर पार्श्ववर्ती। भूतेश्वर पार्श्ववर्ती चक्रवर्ती इव अस्ति। अतः प्रातिपदिकं किं भवेत्? वर्तिन्। वर्तिन्। भूत ईश्वर पार्श्ववर्ती। भूतेश्वरः कः? भूतेश्वर शिवः। पार्श्व इत्युक्ते तत् पश्चात् तत् समीपे। समीपे वर्ती यः वर्तते। यः वर्तते। भूतेश्वर पार्श्ववर्ती, भूतेश्वरस्य पार्श्ववर्ती इत्युक्ते किम्? पार्वती। अत्र वर्तिन् पुल्लिङ्गमस्ति। वर्तिन्। अत्र कुम्भोदरस्य विशेषणमस्ति। कुम्भोदरः कः? शिवस्य अनुचारः, सेवकः। अतः सः सर्वदा शिवस्य समीपे एव तिष्ठति। भूतेश्वरस्य पार्श्ववर्ती कुम्भोदरः। अत्र कुम्भोदरः सिंहः भूयः पुनः किञ्चित् विहस्य इत्युक्ते हास्य मन्दहासं कृत्वा किञ्चित् मन्दहासं कृत्वा अर्थपतिम् इत्युक्ते अत्र कः अर्थपतिः? कः अर्थपतिः? अर्थः इत्युक्ते द्रविणं, धनः। धनस्य पतिः कः? लक्ष्मी विष्णुः। अत्र राजा दिलीपः। भूतेश्वर पार्श्ववर्ती कुम्भोदरः किञ्चित् मन्दहासं कृत्वा अर्थपतिं राजानं दिलीपं बभाषे। दिलीपम् उक्तवान् पुनः। अर्थपतिः, धनपतिः। अवगतम्? आम् महोदय। सर्वेभ्यः अवगतं वा? अत्र
अथ अंधकारं गिरिगह्वराणां दंष्ट्रामयूखैः शकलानि कुर्वन् भूयः सः भूतेश्वर पार्श्ववर्ती किञ्चित् विहस्य अर्थपतिं बभाषे। संधिविच्छेदं करोतु कृपया। अर्थ अंधकारं दीर्घसन्धि सवर्ण दीर्घम अंधकारं गिरिगह्वराणां अंधकारं गिरिगह्वराणां अनुस्वार संधि गिरिगह्वराणां पुनः अनुस्वार संधि दंष्ट्रा मयूखैः अनुस्वार संधि शकलानि कुर्वन् भूयः सः विसर्गलोपः भूतेश्वर पार्श्ववर्ती किंचित् अत्र भूतेश्वर अस्ति किल? संधिः अस्ति वा? गुणसन्धि गुणसन्धि भूतेश्वर पार्श्ववर्ती किंचित् जश्वसन्धि किंचित् विहस्य अर्थपति विहस्यार्थ दीर्घसन्धि बभाषे। तावदेव। अथ अंधकारं सवर्णदीर्घसन्धि सः भूतेश्वर स भूतेश्वर विसर्गस्य लोपः भूत ईश्वर भूतेश्वर गुणसन्धि किंचित् विहस्य जष्ट्वं पुनः विहस्य अर्थपतिं सवर्णदीर्घसन्धि अत्र त्रिषु स्थलेषु अनुस्वारसन्धिः अपि अस्ति। तदनन्तरं व्याकरणांशान् कुर्मः, प्रतिपदार्थान् अपि वदामः। अथ अव्ययम् अंधकारम्। अथ इत्युक्ते किम्? अथ इदानीं तदा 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 अस्मिन् सन्दर्भे अथ इत्युक्ते कदा? राज्ञः सिंहं प्रति उक्तवान् तदनन्तरं। उत्तमम्। दिलीपस्य वचनं श्रुत्वा अंधकारम् अकारान्त पुल्लिङ्ग इति मन्ये। पुल्लिङ्ग अंधकार शब्दः द्वितीय अंधकारं गिरिगह्वराणां द्वितीय एकवचनं। अर्थः तिमिरः। उत्तमं। तिमिरं द्वितीया अस्ति किल? तिमिरं तमः। तमः इत्यस्य पदस्य प्रातिपदिकं कोऽपि जानाति वा? तमस् सकारान्त तमस् पदम्। अग्रे गिरिगह्वराणां गिरिगह्वर शब्दम् अकारान्त पुल्लिङ्ग गिरिगह्वर शब्दम् गह्वराणाम् षष्ठी बहुवचनम्। षष्ठी बहुवचनम्। आम नाम नाम एतत् सर्वं षष्ठी बहुवचनम्। अर्थः कः? गह्वरम् इत्युक्ते गुहा। गिरि गिरौ यत् गुहा अस्ति तेषाम्। उत्तमम्। गिरिगह्वर इति प्रातिपदिकमस्ति। नपुंसकलिङ्गम् अकारान्त नपुंसकलिङ्गं षष्ठी बहुवचनं पर्वतगुहानाम्। अग्रे दंष्ट्रामयूखैः अकारान्त दंष्ट्रामयूखैः मयूखः
अकारान्त पुल्लिङ्ग दंष्ट्रामयूख शब्दः तृतीया बहुवचनं हाँ दंष्ट्रामयूखैः दन्तकिरणैः दन्तकिरणैः दन्तकान्तिभिः उत्तमम् शकलानि अकारान्त नपुंसकलिङ्ग शकल शब्द शकलानि कुर्वन् द्वितीया बहुवचनं उत्तमम् शकलम् इत्युक्ते दंष्ट्रामयूखैः शकलानि कुरु पर्यायपदं न जानामि अत्र गेस् कर्तुं प्रयत्नं करोतु दंष्ट्रामयूखैः तस्य किरणं दन्तस्य किरणैः दन्तानां किरणैः गिरिगह्वराणाम् अन्धकारं गुहानाम् अन्धकारं शकलानि कुर्वन् अन्धकारं किं भवति शकलानि भवति इत्युक्ते शकलानि इत्युक्ते अन्धकारं शकलानि कृष्णवर्णम् एतत् कोऽपि प्रयत्नं करोति कर्तुम् इच्छति वा समस्त अंधकारं दूर करोति अत्र खण्डनं किम् अस्ति सुधा महोदय खण्डनं न अवगतम् खण्डनं खण्डनं सत्यम् ओ breaking the darkness through the light that has emanated from its teeth एवं स्वीकर्तव्यम् खण्डानि अस्तु कुर्वन् शत्रुप्रत्यय अकारान्त तकारान्त पुल्लिङ्ग कुर्वत् शब्दः क्षम्यतां महोदय तकारान्त कुर्वत् शब्द कीदृशः प्रत्ययः अत्र शत्रुप्रत्ययः शत्रुप्रत्ययः वचनं लिङ्गं वचनं लिङ्गं विभक्ति शकलानि कुर्वन् कुर्वन् खण्डानि नपुंसकलिङ्गं कुर्वन् न शत्रुप्रत्यये नपुंसकलिङ्गम् अस्ति चेत् कुर्वन् प्रथमा एकवचनं पुल्लिङ्ग कुर्वत् शब्द द्वितीया एकवचनं प्रथम कुर्वन् कुर्वन् अस्ति यदि स्त्रीलिङ्गम् अस्ति चेत् शत्रुप्रत्यये प्रथम एकवचनं किं भवति कुर्वन्ति कुर्वन् कुर्वत् कुर्वन्ति कुर्वन् कुर्वन्तौ कुर्वन्तः अर्थः कः सकलानि कुर्वन् कुर्वन् कर्तुं करोति कुर्वन् इत्युक्ते करोति एव भूयः भूयः पुनः अतः पुनः सत्यम् अकारान्त पुल्लिङ्गं वा अकारान्त पुल्लिङ्ग भूयः सः अस्तु अकारान्त पुल्लिङ्ग भूय शब्दः प्रथमा एकवचनं पुनः अत्र अव्ययमस्ति भूयः भूयो भूयो नमाम्यहम् इति बहुवारं वयं श्रुतं भूयः पुल्लिङ्गवत् रूपमस्ति परन्तु अव्ययमस्ति
सः दकारान्त पुल्लिङ्ग तद् शब्दं प्रथमा एकवचनं सः अत्र सः कस्य विषये अस्ति? सिंहस्य विषये आ, भूतेश्वर पार्श्ववर्ती भूतेश्वर पार्श्ववर्तिन् शब्दः आ, नकारान्त पुल्लिङ्ग भूतेश्वर पार्श्ववर्तिन् शब्दः प्रथमा एकवचनं आ, किञ्चित् किञ्चित् अव्ययं भूतेश्वर पार्श्ववर्ती तस्य अर्थः कः? सिंहः शिवस्य समीपे यः वर्तते सः सत्यं शिवस्य सेवकः, शिवस्य किङ्करः कुम्भोदरः अस्मिन् सन्दर्भे। किञ्चित् अव्ययं विहस्य किञ्चित् अव्ययं विहस्य हस्य ल्यबन्तं वि उपसर्गं ल्यबन्तं हस्धातोः अतः अव्ययमस्ति। अव्ययम् अर्थपत्तिं न तस्य अर्थः कः? विहस्य मन्दहासं कृत्वा अल्पं त्रुटि किञ्चित् इत्यस्य अल्पं त्रुटि मात्रा एते पर्यायपदानि सन्ति एतानि। विहस्य मन्दहासं कृत्वा अर्थपतिं इकारान्त पुल्लिङ्ग अर्थपति शब्दः द्वितीया एकवचनम् अर्थपतिं राजानम् अर्थपति अत्र राजा सत्यं दिलीप सत्यं बभाषे लिट् लकारम् एकवचनं धातु बभाषे उक्तवान् इति अर्थः। लिट् लकार प्रथमपुरुष एकवचनं सत्यं प्रथमपुरुष एकवचनं लिट् लकारः आत्मनेपदी धातुः अस्ति। भाषते इति अस्ति किल रूपम् आत्मनेपदी उक्तवान् अवदत् इति। अत्र अर्थपतिः इति अस्मिन् सन्दर्भे धनपतिः अस्ति, दिलीपस्य विषये अस्ति। साधारणतया कुबेरस्य विषये अर्थपतिः इत्यपि उच्यते। अस्तु धन्यवादः। सुधा महोदय, भवती समासानां विभेदनं कर्तुम् इच्छति वा? प्रयत्नं करोमि। प्रथमं किम्? गिरिगह्वराणां गिरेः गह्वराणि तेषाम् उत्तमं। षष्ठी तत्पुरुष। तस्मात् पूर्वम् अन्धकारम् इत्यपि अन्धकारं कुम्भकारः समास न श्रूयते, पुनः वदतु। समास न केवलं समास इति एव श्रूयते। उपपद समास विग्रहं किम्? करोति इति। भवत्याः सर्वाणि पदानि न सम्यक् श्रुतं। केवलं मम सर्वे सुधा महोदयां सम्यक् श्रोतुं न
प्रथमं पदम् ऐ थिङ्क् आ, न श्रूयते आ, तदनन्तरं श्रूयते आ, पुनः प्रयत्नं Okay. करोतु। I don't know what's going wrong. I said upapada samasah. आ, Andhakaram karoti iti. न न कुम्भकारः तस्य विग्रहं किम्? Oh, kumbhakarah. It should be कोऽपि स्मरति वा? कुम्भकारः तस्य विग्रहं किम्? कुम्भं करोति इति कुम्भकारः कुम्भं करोति इति कुम्भकारः। तादृशम् अन्धकारं किं भवेत्? Can it be andham karoti? आ, Andham karoti iti. अन्धं करोति इति अन्धकारः। Andhakarah. आ, Tam. तम् उपपदसमासः। उत्तमम्। Upapadasam. अन्धं करोति इति अन्धकारः तम्। गिरिगह्वराणां गिरेः Dehi gahparani tesham. अत्र टङ्कणदोषः अस्ति, शुद्धिं करोमि। दंष्ट्रामयूखैः दंष्ट्राणां मयूकः तैः दंष्ट्राणां मयूकैः तत्पुरुष तृतीया किमर्थं तृतीया? मयूखैः तैः एवं न किल। दंष्ट्राणां ओ षष्ठी तत्पुरुष षष्ठी तत्पुरुष अत्र तत्शब्दं समासस्य नाम समास प्रभेदः न निर्णयं करोति। अत्र विग्रहे दंष्ट्राणां मयूखाः मयूखाः अतः षष्ठी तत्पुरुषः। अग्रे सकलानि कुर्वन् भूयः सः भूत ईश्वर पार्श्ववर्ती भूत can I split it भूतानाम् ईश्वरः भूतेश्वरः कीदृशः भूतानां षष्ठी तत्पुरुष भूतेश्वरस्य पार्श्ववर्ती अगेन षष्ठी तत्पुरुष पार्श्ववर्ती इत्यपि वयं पुनः विग्रहं लेखितुं शक्नुमः किल। पार्श्वे पार्श्वे वर्ती वर्तते पार्श्वे वर्तते पार्श्ववर्ती उपपदसमासः। प्रथमं भूतानाम् ईश्वरः भूतेश्वरः षष्ठी तत्पुरुषः पार्श्वे वर्तते इति पार्श्ववर्ती उपपदसमासः मिलित्वा भूतेश्वरस्य पार्श्ववर्ती भूतेश्वर पार्श्ववर्ती षष्ठी तत्पुरुष। तिम् अर्थानां पतिः तम् अर्थानां पतिः षष्ठी तत्पुरुष अर्थस्य अर्थः अत्र एकवचनत्वेन स्वीक्रियते। वेल्त् we don't say wealth, right? एवं उत्तमम्। प्रश्नान् पृच्छतु। क्रियापदं बभाषे कः बभाषे कः बभाषे सः बभाषे सः बभाषे भूतेश्वर पार्श्ववर्ती
तस्य प्रश्नः कः? कीदृशः कीदृशः कीदृश सः? सः बभाषे हा, भूतेश्वरपार्श्ववर्ती उत्तमम्. हम्म. किञ्चित् विहस्य वर्तपतिम्. Can I say किं बभाषे कं अर्थपतिं बभाषे? कं बभाषे हा, अर्थपतिं बभाषे हा. किं how do I अन्धकारम् able to get the next question, Mahodaya. कोऽपि अन्य कोऽपि प्रयत्नं कर्तुम् इच्छति वा? अग्रे किं प्रष्टव्यम्? किं कृत्वा बभाषे? किं कृत्वा बभाषे? समाधानं किं तस्य? शकलानि कुर्वन्. शकलानि कुर्वन् अथवा विहस्य. विहस्य अपि वक्तुं शक्यते. विहस्य. विहस्य I bring किञ्चित् विहस्य or can we किञ्चित् विहस्य अपि वक्तुं शक्यते. किञ्चित् विहस्य किञ्चित् विहस्य अर्थपतिं बभाषे. then yeah andhakaram I want to bring andhakaram कथं किम् अत्र कुर्वन् इत्युक्ते किम् अत्र? having done सत्यं. अन्धकारं दूरीकुर्वन् सिंहः राजानं बभाषे, उक्तवान्. किञ्चित् मन्दहासं कृत्वा अन्धकारं दूरीकुर्वन् किञ्चित् मन्दहासं कृत्वा सिंहः राजानम् उक्तवान्. सामान्यार्थः. किं कुर्वन् बभाषे? किं कुर्वन् बभाषे किं कुर्वन् बभाषे शकलानि कुर्वन् बभाषे then come or किं शकलानि कुर्वन् अन्धकारं then तेषाम् अन्धकारं गिरि गह्वराणाम् अन्धकारं शकलानि कुर्वन् कैः शकलानि कुर्वन् दंष्ट्रामयूखैः शकलानि कुर्वन् and then विहस्य किं कृत्वा किञ्चित् विहस्य and then कं बभाषे अर्थपतिं बभाषे. अथ भूयः एतदपि अवशिष्यते.
कं बभाषे भूयः कीदृशं बभाषे भूयः आ, अगेन् आ, अगेन् आ, पुनः आ। अथ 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 तस्य प्रश्नः कः? न कदा बभाषे अथ बभाषे तस्मिन् समये राजानः राज्ञः वचनं श्रुत्वा किं कुर्वन् बभाषे आरब्धं कः बभाषे सः बभाषे ईदृशः सः भूतेश्वरपार्श्ववर्ती किं कुर्वन् बभाषे शकलानि कुर्वन् बभाषे किं शकलानि कुर्वन् अन्धकारं शकलानि कुर्वन् बभाषे केषाम् अन्धकारं गिरिगह्वराणां कैः शकलानि कुर्वन् दंष्ट्रामयूखैः तदनन्तरं कदा बभाषे अथ बभाषे किं कृत्वा बभाषे किञ्चित् विहस्य कं बभाषे अर्थपतिं कथं बभाषे भूयः पुनः उत्तमम् अन्वय क्रमः कः? सः भूतेश्वरपार्श्ववर्ती किञ्चित् विहस्य गिरिगह्वराणां किञ्चित् विहस्य दंश्रामयूखैः गिरिगह्वराणाम् अन्धकारं शकलानि कुर्वन् भूयः अर्थपतिं बभाषे अथ दंष्ट्रामयूखैः गिरिगह्वराणाम् अन्धकारं शकलानि कुर्वन् किञ्चित् विहस्य भूतेश्वरपार्श्ववर्ती सः अर्थपतिं भूयः बभाषे तात्पर्यम् अत्र पर्यायपदानि योजयतु। अवगतं वा सर्वेभ्यः? सुलभमेव किल? अस्तु, अग्रिम श्लोकमस्ति 47तम श्लोकः। हर्ष महोदय कृपया पठतु। एकात् पत्रं जगतः प्रभुत्वं नवं वयः कान्तमिदं वपुश्च अल्पस्य हेतोर्बहु हातुम् इच्छन् विचारमूढः प्रतिभासि मे त्वम्। उत्तमम्। एतत् पदं पुनः पठतु। हातुम् इच्छन् विचारमूढः। सर्वम् एकवारं पुनः पठतु। एकात् पत्रं जगतः प्रभुत्वं नवं वयः कान्तमिदं वपुश्च अल्पस्य हेतोर्बहु हातुम् इच्छन् विचारमूढः प्रतिभासि मे त्वम्। अत्र एकातपत्रम् अस्ति। एकात् पत्रं न एकातपत्रम्। एकातपत्रं जगतः प्रभुत्वं नवं वयः कान्तमिदं वपुश्च अल्पस्य हेतोर्बहु हातुमिच्छन् विचारमूढः प्रतिभासि मे त्वम्। सिंहः पुनः अग्रे वदति एकातपत्रं जगतः प्रभुत्वम् एकातपत्रम् अत्र अस्तु अग्रे अग्रे वक्ष्यामि। नवं वयः इत्युक्ते नवं मीन्स् नूतनं। नवं वयः भवान् यौवनः
भवतः वयः भवान् यौवनः एव कान्तम् इदं वपुः वपुः इत्युक्ते शरीरं शरीरं इदं वपुः कान्तं कान्तम् इत्युक्ते क्रान्तिः सुन्दरम् इति तेजस् स्वीकुर्मः हा सुन्दरम् सुन्दर भवतः शरीरं सुन्दरमस्ति भवान् सुन्दरः अस्ति भवतः वयः अपि नवमेव भवान् यौवनः एव भवान् जगतः एकातपत्रं प्रभुत्वम् अस्ति भवान् छत्रपति अस्ति हिंदी भाषायामपि छत्रपति इति वदामः किल कस्य विषये वदामः छत्रपति साधारणतया राजा शिवा विषय शिवा शिवाजी छत्रपति शिवाजी सत्यम् इत्युक्ते किं छत्रपति इति किमर्थं वदामः विश्वस्य पतिः तत्र गूढार्थः कः छत्रम् इति सः वर्तते छत्रम् सर्वेभ्यः रक्षणं करोति छत्रं सत्यं सत्यं यः कोऽपि छत्रस्य अधोभागे अस्ति तेषां रक्षणं करोति साम्राट् अस्ति केवलं राजा न साम्राट् विश्वस्य अधिपतिः तस्य छत्रमस्ति सार्वभौमत्वम् अस्ति so whoever is under that umbrella is protected by the chakravarti evam arthah भवतः एकातपत्रं प्रभुत्वम् अस्ति एतत् सर्वम् अस्ति अल्पस्य हेतोः हातुम् इच्छन् विचारमूढः एतत् सर्वं हातुम् इत्युक्ते हातुं स्वयं हन्तुं त्यागं कर्तुं त्यक्तुं एतत् सर्वं यौवनं सुन्दरशरीरं प्रपञ्चस्य आधिपत्यम् एतत् सर्वं हातुं त्यक्तुं भवान् उत्सुकः अस्ति किमर्थम् उत्सुकः अस्ति अल्पस्य हेतोः अत्र अल्पः कस्य विषये अस्ति कस्याः विषये अस्ति धेनोः विषये अल्पस्य हेतोः बहु इत्युक्ते एतत् सर्वं प्रभुत्वं वयः सुन्दरं शरीरम् एतत् सर्वं हातुं त्यागं कर्तुं त्यक्तुम् इच्छन् अस्ति भवान् एषः विचारः मूढः इति मम प्रतिभासि मम दृश्यसे इति वदति सिंहः अवगतम् so you are young you are very handsome and you are a chhatrapati you are an emperor you want to tyagam all of this for some very trivial reason which is protecting a cow so such thought is it appears to be murkhatvam to me इति सिंहः वदति पठतु कृपया सामान्यर्थः सिंहः उक्तवान् तस्य सार्वभौमत्वम् अस्ति त्वं यौवने अस्ति तव सुन्दरशरीरम् अपि अस्ति एतत् सर्वं न्यूनकारणेन
वक्तुं सिद्धः अस्ति। एषः तव निर्णयः मूर्खत्वम् इव दृश्यते। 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 अवगतं वा? आम्। सर्वेभ्यः अवगतं वा? पदविच्छेदं करोतु। एकातपत्रं तत्र अनुस्वारसन्धि जगतः प्रभुत्वं नवं तत्रापि अनुस्वारसन्धि वयः कान्तमिदं कान्तम् इदं अनुस्वारसन्धि वपुश्च वपुः च अल्पस्य हेतुः न वपुः च तत्र कीदृशः सन्धिः अस्ति? वपुश्च तत्र विसर्गस्य सकारादेश तदनन्तरं श्रुत्वसन्धि। अल्पस्य हेतुः तत्र विसर्गस्य उत्वं तदनन्तरं गुणसन्धि। पुनः हेतुः बहु। किमर्थं हेतुः? हेतोः बहु। हेतोर्बहु। हेतोर्बहु। विसर्गस्य रेफादेश। सॉरी, विसर्गस्य रेफादेश। हातुम् इच्छन्। So hatum ichan, it's just a gunitaakshara. Vichar mudha pratibhasi me tvam. उत्तम। एक आतपत्रम् जगतः प्रभुत्वं नवं वयः कान्तम् इदं वपुः च अल्पस्य हेतोः बहु हातुम् इच्छन् विचारमूढः प्रतिभासि मे त्वम्। यथा भवत्या एक आतपत्रं सवर्णदीर्घसन्धि वपुश्च विसर्गस्य सकारादेशः पुनः श्चुत्वं हेतोर्बहु रेफादेशः अत्र अनुस्वारसन्धिः अपि अस्ति। एकातपत्रं तत्र पदत्रयमस्ति। एक आतपत्रम्। आतप इत्युक्ते sun or heat. संस्कृते प्रयत्नं करोतु कृपया। सत्यं। एक आतप त्र कदा उपयुज्यामः? त्रायते त्रायते त्रायते। मंत्र इत्युक्ते मननात् त्रायते। मननात् त्रायते। एक आतपत्र इति पदमस्ति। अम् अस्ति, अतः अत्र नपुंसकलिङ्गं पदमस्ति। So एक आतपत्रं एक आतपत्र अकारान्त नपुंसकलिङ्गं द्वितीया विभक्ति। द्वितीया एव। अर्थः कः? सार्वभौमत्वं। सार्वभौमत्वम् एकछत्रं। इस सर्वनाम? न जगतः। सो जगतः तो तकारांत पुल्लिंग जगत शब्द षष्ठी विभक्ति एकवचनम। जगतः त्रिलोकः न त्रिलोक विश्वस्य लोकस्य भुवनस्य विष्टपस्य
इत्यादि प्रभुत्वं प्रभुत्वं सो प्रभुत्व अकारांत पुल्लिंग प्रभुत्व शब्द द्वितीया विभक्ति एकवचनं नपुंसकलिङ्गं पदमस्ति ओ नपुंसकलिङ्गम् आम् अर्थः So, कः प्रभुत्वं मीन्स संयमः नियन्त्रणं सत्यं स्वामित्वं सत्यम् स्वामी एवमपि वक्तुं शक्नुमः सत्यं सत्यं नवम नव अकार इट्स अ नपुंसकलिंगम और पुल्लिंगम पुनः नपुंसकलिङ्गमेव सर्वम् ओके एतत् सो प्रथमपदे यत्किमपि अस्ति सर्वं नपुंसकलिङ्गं पदमेव ओके सो अकारांत नपुंसकलिंगम नव शब्द द्वितीया विभक्ति एकवचनं नूतनं नूतनं सत्यं वयः सो वयस् शब्द सकारांत शब्द सकारान्त वयस् शब्दः शब्द प्रथमा विभक्ति एकवचनम और नपुंसकलिंगम नपुंसकलिङ्गमेव देन द्वितीया विभक्ति द्वितीया विभक्ति एकवचनं वचनम वयः आयु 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 और आयुम आयु विसर्गः नास्ति विसर्गः नास्ति ओके सो इट्स आयुष शब्द प्रातिपदिकम राइट आयु शब्द आयुष इज अ प्रातिपदिकम पश्यामः आयु एव उकारांत आयुष शब्द एकक्षणम् एवं न कोशे पश्यामः आयुः पुल्लिङ्गे पुल्लिङ्गरूपमपि अस्ति समानार्थम् आयुः अपि अस्ति आयु नपुंसकलिङ्गे अस्ति उकारान्तपदम् उकारान्तपदम् ओके अत्र आयुः इति अपि अहं स्थापयामि पुल्लिङ्गे नपुंसकलिङ्गे ओके वयस् शब्द राइट ओके कांतम अकारांत नपुंसकलिंगम और पुल्लिंगम आई डोंट नो कांत शब्द द्वितीया विभक्ति एकवचनम कांतम मीन्स क्रांति और सुंदरम सुंदरम मनोरमं शोभनम इदम इदम मकारांत नपुंसकलिंगम इदम शब्दस्य द्वितीया विभक्ति एकवचनम इदं वपुः इदं शरीरं कौन्तेय भगवद्गीतायाम् आगच्छति सो द्वितीया विभक्ति एकवचनम इदम अयम एतत् अयं न अयं पुल्लिङ्गशब्दं किल आम् वपुः उकारांत पुल्लिंगम वपु शब्द नपुंसकलिंगम उकारांत नपुंसकलिंगम वपु शब्द द्वितीया विभक्ति एकवचनम शरीरम सत्यं शरीरमेव परन्तु अत्र सकारान्तं पदमस्ति वपुस् इति प्रातिपदिकम् दर्शयामि वपुस् इति सकारान्त नपुंसकलिङ्गं पदम् अस्ति वपुः वपुसी वपुंसि
आम्. ओके. अव्ययमस्ति अग्रे अल्पस्य अल्प अकारान्त पुल्लिंग अल्प शब्द षष्ठी विभक्ति एकवचनम्. किञ्चित् अल्पस्य न्यूनस्य सत्यं सूक्ष्मस्य त्रुटेः हेतोः. सो उकारान्त पुल्लिंग हेतु शब्द षष्ठी विभक्ति एकवचनम्. अर्थः कः? अर्थ हेतोः पर्पस् हेतोः कारणेन सत्यं कारणस्य आम् सत्यं बहु उकारान्त पुल्लिंग बहु शब्द प्रथमा विभक्ति द्वितीया अस्ति द्वितीया. ओके. बहुलम् अधिकं पुल्लिङ्गं न नपुंसकलिङ्गं पदमस्ति. ओके. नपुंसकलिङ्गं बहु. हातुम् इस् तुमुन् प्रत्ययः. अतः अव्ययम्. ओके. ऐ थिङ्क् धातु हन हन धातु. हातुं त्यक्तुं त्यागं कर्तुं त्यक्तुं परित्यक्तुं हा धातु महोदय. हा धातु. ओके. इच्छन् इट्स् इष् धातुः. क्षम्यतां यदि हन् धातुः अस्ति चेत् हन्तुं आम्. तुमुन् रूपम्. ओके. इच्छन् इट्स् इष् धातु. तकारान्त पुल्लिंग इच्छत् शब्द प्रथमा विभक्ति एकवचनम् इच्छन्. कीदृशः प्रत्ययः अत्र? शत्रुप्रत्ययः. शत्रुप्रत्ययः पुल्लिङ्ग एकवचनम्. इच्छन् वञ्चन्. विचारमूढः अकारान्त पुल्लिंग प्रथमा विचारमूढ शब्द प्रथमा विभक्ति एकवचनम्. विचारमूढ मीन्स विचार मीन्स थिंकिंग. बाध्य विचारेण बाध्य समथिंग. विचारे मूर्खत्वं यः दर्शयति. विचारे मूर्खः. कार्य ज्ञानहीन. कार्य अकार्य ज्ञानहीनः. प्रतिभासी. So it's prati is उपसर्ग भा धातु. क्रियापदम् अस्ति अत्र सत्यं. भा धातुः कर्तरि लट् लकार मध्यम पुरुष एकवचनम्. अर्थः कः? मीन्स प्रति जानीहि और जानी न दृश्यसे appears to me. ओके. दृश्यसे. त्वं विचारमूढः इति प्रतिभासि मे प्रतिभासि. So you appear like a मूर्खः to me because you want to do tyagam of all of these things just for a very trivial reason. एवं वदति सः. Okay, मे I think it's a द्वितीया और मन्ने
मे is अस्मद् दकारान्त अस्मत् शब्दस्य त्रिषु लिंगेषु सर्वनाम शब्द द्वितीया और चतुर्थी मम सो द्वितीया विभक्ति द्वितीया न द्वितीया रूपं किम् अहम् आवां वयं मां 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 अम्मा आवां मे नास्ति मे नास्ति मे मे नास्ति चतुर्थौ अस्ति चतुर्थौ मे मम मे षष्ठी अपि अस्ति मम मे आवयोः नौ अस्माकं नः राइट मे षष्ठी और चतुर्थी सो चतुर्थी अत्र अत्र अस्तु अग्रे वक्ष्यामि अत्र षष्ठी स्वीकुर्मः अग्रे वक्ष्यामि त्वं ओके मम त्वं युष्मद् दकारान्त युष्मद् शब्द सर्वनाम शब्द त्वं प्रथमा विभक्ति एकवचनम् कस्य विषये अस्ति अत्र दिलीपस्य विषये सत्यम् अत्र मे इति चतुर्थी विभक्त्यामपि आगन्तुं शक्नोति षष्ठी विभक्त्यामपि आगन्तुं भवितुम् अर्हति साधारणतया एवं सौम्या महोदयया उक्तं संस्कृते मम प्रतिभासि मम दृश्यसे इति षष्ठी इति स्वीकर्तव्यम् इति सा उक्तवती चतुर्थी तु आङ्ग्लभाषायाः अनुवादं यदि कुर्मः appears to me for me आङ्ग्लभाषायाम् अस्ति प्रादेशिकभाषासु अपि एवमेव अस्ति मुझे ऐसा लगता है समथिंग लाइक दैट परंतु संस्कृते षष्ठी भवेत् इति सौम्या महोदया उक्तवती मल्लिनाथस्य व्याख्याने अपि षष्ठी विभक्ति एव दीयते इति अपि सा उक्तवती सो इट्स जस्ट ए किं वदामः that's how it is in Sanskritam certain usages are in certain vibhaktis kila so दृश्यसे मम दृश्यसे इति स्वीकर्तव्यम् इति मह्यम् इति साधु एव परन्तु साधारणतया षष्ठी एव समुचितम् अस्ति इति महोदयया उक्तम् अस्तु समासानां विभेदं करोतु कृपया एक आतप त्रम् आतप इत्युक्ते किम् आतप अर्थम् आतप सार्वभौमत्व सर्वस्य सार्वभौमः इत्यस्ति केवलम् आतप सुभाषिते अपि दृश्यते वयं दृष्टवन्तः किल वृक्षः आतपात् रक्षणं करोति किमपि किमपि अस्ति ओके सूत्राय एक आतपेन त्रायते आतपेन न आतपात् आतपात् त्रायते सूर्यस्य किं वदामः ग्रीष्मत्वं उष्णत्वं सत्यम् उष्णत्वात् त्रायते
आम् पद्मानाम् आतपात् भयं तादृशम् आगच्छति किल सम्यक् अनन्तरं वज्रात् वृक्षाणां भयम् अनन्तरं दुर्जनात् साधूनां भयम् इति सत्यं सुभाषितम् सुभाषितं सत्यं सत्यं आतपात् त्रायते आतपात् त्रायते इति आतपत्रम् आतपत्र आतपत्र तम् आतपत्रं यदि नपुंसकलिङ्गम् अस्ति चेत् हा कीदृशः समासः पञ्चमी तत्पुरुष आतपात् आतपात् त्रायते और उपपद नो नॉट उपपद एव उपपद आतपात् त्रायते आतपात् त्रायते इति उपपदमेव नौ एक आतपत्रम् एक कथं करणीयम् एक अत्र पश्यतु किं वदति सिंहः भवतः दिलीपम् उद्दिश्य वदति भवतः एकातपत्रं प्रभुत्वम् अस्ति प्रभुत्वम् इत्यस्य विशेषणमस्ति एकातपत्रं प्रभुत्वम् अस्ति सो किं वदामि सार्वभौमत्वम् अस्ति your governance is that of a it's like a emperor. You govern like an emperor. Your kingdom, your governance or whatever your domain is that of an empire. एकछत्रेण जनान् त्रायते और एकछत्रा सत्यं सत्यं सत्यम् अतः अत्र प्रभुत्वम् इत्यस्य विशेषणमस्ति एकातपत्रम् अतः कीदृशं समासम् आर् वी टाकिङ्ग् अबौट् एका आर् वी टाकिङ्ग् अबौट् आतपत्र बहुव्रीहि Bahuvrihi. We are not talking about Chhatra. We are not talking about Atapa. We are not talking about the fact that it is protecting from something. Bahuvrihi. Satyam. Katham bhavet vigraham. Ekam atapatra. Ekam atapatram. येन सह तम किमर्थं येन वन आतपत्रं क्षम्यताम् आतपत्रम् इत्युक्ते किं छत्रम् इति किल छत्रम् एकं छत्रं यस्य सह तं यस्य तत् नपुंसकलिङ्गं तत् एकम् आतपत्रं यस्य तत् सो आतपत्र इत्यस्य छत्रम् इति स्वीकरोतु एकछत्रम् इति भवति सो not talking about one we are not talking about chhatra we are talking about prabhutvam ekachatram iti one umbrella we are not talking about the umbrella itself atah visheshanam asti so ekam atapatram yasya tat it is in the dvitiya vibhakti mohoday right satyam dvitiya vibhakti so yasya tat and again tat no ekam atapatram yasya ekatapatram then tat no but after yasya we have to write tat shabdasya
tat is for Titiya, no? And tadanantaram we are determining the Dvitiya Vibhakti, right? साधारणतया कथं लेखिष्यामः पुल्लिङ्गम् अस्ति चेत् Ekam adpatram yasya saha. एकः छत्रः यस्य सः Right. And then we'll say tam. And then tat. तदनन्तरं तं So I think it's missing, right? एकं Yasya. पादपत्रं यस्य सः तत् Mahodaya, it will be tat only because prabhutvam is napumsakam. Yasya tat tat. That's what I'm telling. सत्यं धन्यवादः सत्यम् अवगतं वा एतत् पदं कथम् एवं समासं भवति इति सर्वेभ्यः अवगतं वा किञ्चित् कष्टमस्ति परन्तु अग्रे Okay, now vicharamudha. Vicharaha mudha yena saha. न एवं साक्षात् एतत् पदं साक्षात् दिलीपस्य विषये एव अस्ति किल किमर्थं बहुव्रीहि विचारेण मूढः विचारे मूढः in his thoughts he is a मूर्खः सप्तमी सप्तमी मम अत्र एकः संशयः अस्ति साधारणतया सप्तमी तत्पुरुषः नैपुण्यम् इति भावे उपयुज्यते अत्र मूर्खत्वं विचारे मूढः किमर्थम् इति अहमपि सम्यक् न जानामि सो महोदय sorry यथा हर्षा महोदयया उक्तं विचारेण मूढः इति न भवति वा विचारेण मूढः एवमपि वक्तुं शक्यते by his thoughts he is a मूर्खः but महोदय सप्तमी तत्पुरुष we have शौण्डः कितवा and धूर्तः तदेव मया उक्तं मूढः शौण्डः इत्यस्य पर्यायरूपेण स्वीकर्तव्यं वा मूढता प्रत्ययः अस्ति विचारेण मूढ अपि सम्यक् राइट सत्यं विचारेण मूढः तृतीया यदि सप्तमी स्वीकुर्मः चेत् स्वीकर्तुं शक्नुमः वा विचारे मूढः निपुणः शौण्डः इत्यादि उपयुज्यते किल सप्तमी अपि सम्यक् कथं सम्यक् मूढः इति like if we take earth like a murkha so opposite of nipunaha is also possible in saptami मम अपि संशयः अस्ति तत्र विचारेण मूढः तृतीया प्रायः तृतीया अपि साधु एव by his thoughts he is a मूर्ख अस्तु अहमपि सम्यक् न जानामि पृष्ट्वा वक्ष्यामि ओके शौण्ड धूर्ता कितव शब्दः धूर्तः परन्तु मूढः इति धूर्तः न किल शौण्डः कितव प्रवीण पंडित कुशल निपुण पटु समर्थ सुरार्थ and तृतीया
Kalaha Nipuna Mishra. Then Kartum Karanam Tapratyanta. परन्तु मूढः ताप्रत्ययान्तम् न किल अहं न जानामि महोदय. अस्ति मुः प्लस् ता. अस्तु प्रायः तृतीया अपि भवेत्. अस्तु अहं कामपि पृष्ट्वा पुनः वक्ष्यामि अग्रे. आम्. तावदेव. प्रश्नान् का प्रष्टुमिच्छति? रुक्मिणी महोदय भवती प्रष्टुमिच्छति वा? अस्तु महोदय. प्रभासी इति क्रियापदं प्रतिभासी ऐम् सारी प्रतिभासी क्रियापदं तत्र अस्ति इत्यपि अध्याहृतं क्रियापदम् अस्ति. ओके. सो प्रतिभासी ओके. प्रतिभासी दृश्यसे. इट अपियर्स टू मी. ओके. सुधा महोदय प्रश्न अस्ति वा? I didn't understand pratibhasi. दृश्यसे appears to me. दृश्यसे. But it is in madhyama purusha ekavachanam. भवान् दृश्यसे. You त्वं दृश्यसे. You appear to me. Okay. So कः प्रतिभासी साधु न साधु वा? कः प्रतिभासी? त्वं प्रतिभासी. ओके. सो साधु एव. ओके. सो कः प्रतिभासी? त्वं कीदृशः? त्वं विचारमूढः. विचारमूढः कं the whole श्लोकं महोदय. Anyway, किं इच्छन् एवं कर्तुं शक्नुमः, परन्तु किञ्चित् कष्टदायकं भवति. प्रथमपादे यत्किमपि अस्ति तस्य अस्ति इति स्वीकरोतु. एकात्मत्रं जगतः प्रभुत्वं नवं वयः अनन्तरं इदं कान्तं वपुः अस्ति. वपुश्च. सो एवं कुर्मः चेत् प्रायः सुलभं भवेत्. ओके. पुनरेकवारं श्लोकं द्रष्टुम् इच्छामि. ओके. अस्ति इति अध्याहारः. कः अस्ति? कम् अस्ति? प्रभुत्वम् अस्ति. कीदृशं प्रभुत्वम्? एकादपत्रं. क्षम्यतां, किम् अस्ति? नपुंसकलिङ्गं पदमस्ति. किम् अस्ति? प्रभुत्वम् अस्ति. कीदृशं प्रभुत्वम्? एकादपत्रं
प्रभुत्वं कस्य एकातपत्रं प्रभुत्वं जगतः एकातपत्रं प्रभुत्वं कीदृशः कम् अस्ति नवम एवं न so this is one thing so you have this kingdom or governance of this type and then this is the second set of qualifications and this is the third set of qualifications so पुनः कम् अस्ति वयः अस्ति किम् अस्ति एतत् सर्वं किम् अस्ति किम् अस्ति वयः अस्ति कीदृशं वयः नवम सत्यं नवम वयः पुनः कीदृशं अस्ति पुनः किम् अस्ति वपुः वपुः अस्ति कीदृशं वपुः इदं वपुः कीदृशम् इदं वपुः कान्तिं कान्ति इदं वपुः उत्तमम् ओके द्वितीय पादे ओके दर्शयामि वा पुनः दर्शयामि वा न अब ओके या कृपया दर्शयतु महोदय ओके प्रतिभासि इदानीं प्रतिभासि प्रतिभासि कः प्रतिभासि त्वं प्रतिभासि कीदृशः प्रतिभासि विचारमूढः प्रतिभासि इच्छन् how do I bring in इच्छन् कथं कः प्रतिभासि त्वं प्रतिभासि कीदृशः त्वं विचारमूढः त्वं अल्पस्य हेतोः बहुहातुम् इच्छन् किमर्थम् ओके सो किमर्थं विचारमूढः प्रतिभासि इच्छन् विचारमूढः प्रतिभासि किम् इच्छन् विचारमूढः प्रतिभासि हातुं बहु हातुं इच्छन् विचारमूढः प्रतिभासि हेतुः केन कारणेन no बहु सो कानि बहु हातुम् इच्छन् no not कानि हेतुः कस्य कारणेन कस्य कारणेन I don't know क्षम्यतां सम्यक् न श्रूयते महोदय सर्वेभ्यः एवमेव अस्ति वा आम् अस्तु चिन्ता नास्ति अहं दर्शयामि सम्यक् एव कः प्रतिभासि त्वं प्रतिभासि कीदृशः प्रतिभासि विचारमूढः किं कुर्वन् त्वम् इच्छन् त्वं किं कर्तुम् इच्छन् हातुम् इच्छन् किं हातुं बहु हातुं कस्य बहु हातुं हेतोः बहु हातुं
कस्य हेतोः अल्पस्य हेतोः Okay. कस्य प्रतिभासि वयं षष्टिविभक्त्यां स्वीकृतम् अतः कस्य प्रतिभासि मे अथवा मम प्रतिभासि अवगतम्? महोदय मम प्रश्नः एकः वर्तते। पृच्छतु महोदय। बहु इति पदस्य द्वितीया विभक्त्यन्तम् अस्ति इति, परन्तु श्लोके बहु इति पदं हातुम् इति पदेन सह गच्छति किल? बहु हातुम् इति इत्युक्ते बहु इति पदस्य किं बहुनि बहूनि इति भवति किल? बहुनि नपुंसकलिङ्गे। ओ अस्तु, नपुंसकलिङ्गे भवतु, अवगतम्। अत्र बहु किं सूचयति श्लोके? उपरिस्तः एते त्रयाः विषयाः। सत्यम्। एकातपत्रं, जगतः प्रभुत्वं, नवं वयः, इदं कान्तं, कान्तं शरीरम्। सत्यं सत्यं। बहु अत्र तान् सूचयति। सो all these you are going to lose. किमर्थम्? अवगतं वा सर्वेभ्यः? प्रश्नाः सन्ति वा अत्र? अस्तु, अन्वयक्रमे हर्षमहोदय भवती प्रयत्नं करोतु। रुक्मिणी महोदयाः कनेक्षन् सम्यक् नास्ति। Okay, so building up. Tvam एकातपत्रं प्रभुत्वं त्वं जगतः एकातपत्रं प्रभुत्वं त्वं न तव किल योर् भवतः प्रभुत्वम् अस्ति। आम् तव प्रभुत्वम् अस्ति। तव जगतः एकातपत्रं प्रभुत्वं नवं वयः कान्तम् इदं वपुः च अस्ति अल्पहेतोः बहु हातुम् इच्छन् विचारमूढ मे प्रतिभासि। तव जगतः एकातपत्रं प्रभुत्वं नवं वयः कान्तम् इदं वपुः च अस्ति अल्पस्य हेतोः बहु एतत् सर्वम् इति अत्याहृतमस्ति। अल्पस्य हेतोः बहु हातुम् इच्छन् त्वं विचारमूढः इति मे प्रतिभासि। अवगतं वा? एकवारं सौम्यमहोदयायाः अन्वय आकाङ्क्षाक्रममपि पश्यन्तु। सा किञ्चित् भिन्नरूपेण कृतवती। कुत्र अस्ति कुत्र अस्ति सौम्या महोदया? लिङ्क् प्रेषयिष्यामि, व्योमलागे अस्ति। यथा सा कृतवती तदपि साधु एव, परन्तु किञ्चित् कठिनमस्ति। मम अवगमने किञ्चित् कठिनमस्ति, अतः मया एवं कृतम्। अस्तु, अन्ये प्रश्नाः सन्देहाः सन्ति वा? समापयामः वा? यदि वयं शनिवासरे मेलितुं शक्नुवन्ति वा सर्वे? आगामि शनिवारे? मम मनसि एवं विचारः अस्ति, यदि वयं
सेप्टेम्बर् मासे 12 श्लोकान् समापयामः चेत् अक्टोबर् नवम्बर् मासपर्यन्तं रामनारायण महोदय छन्दः अलङ्कार विषये पाठयिष्यति जनवरी मासे अभ्यासान् कुर्मः डिसेम्बर् मासं बफर् रूपेण भविष्यति. So I don't want to stretch everything to the last minute. So I would like to finish everything Anvayakrama in September if possible. महोदय 22 सेप्टेम्बर् तः नवरात्रि आरम्भं 22 सेप्टेम्बर् आरभ्य तदनन्तरं एकः अद्य शनिवारे अहम् आगन्तुं शक्नोमि. So let's try to finish before September 22nd then. Then let's take a virama for the Navaratri. एवं कुर्मः वा? शनिवासरे समयः एव 8:00 एव. अस्तु अद्य श्लोकद्वयं समाप्तं 10 श्लोकाः अवशिष्यते 5 कक्षाः आवश्यकम्. We'll try to finish by September 22nd before Navaratri starts. Then we can be free for Navaratri. अस्तु सुधा महोदय मङ्गलश्लोकं करोतु समापयामः. पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ॐ शान्ति शान्ति शान्तिः. हरिः ॐ श्री गुरुभ्यो नमः. हरिः ॐ. धन्यवादः महोदय. धन्यवादः महोदय.